उमामहेश्वरस्तोत्रम् नमः शिवाभ्याम् नवयौवनाभ्याम् परस्पराश्लिष्ट वपुरधराभ्याम् नगेन्द्रकन्या वृषकेतनाभ्याम् नमो नमः शंकर पार्वतीभ्याम् नमः शिवाभ्याम् सरसोत्सवाभ्याम् नमस्कृताभीष्ट वरप्रदाभ्याम् नारायणे नार्चित पादुकाभ्याम् नमो नमः शंकर पार्वतीभ्याम् नमः शिवाभ्याम् वृषवाहनाभ्याम् विरिंचि विष्णुविंद्र सुपूजिताभ्याम् विभूतिपाटीर विलेपनाभ्याम् नमो नमः शंकर पार्वतीभ्याम् नमः शिवाभ्याम् जगदीश्वराभ्याम् जगत्पतिभ्याम् जयविग्रहाभ्याम् जम्भारिमुख्यैः अभिवन्दिताभ्याम् नमो नमः शंकर पार्वतीभ्याम् नमः शिवाभ्याम् परमौषधाभ्याम् पञ्चाक्षरी पञ्जर रंजिताभ्याम् प्रपंच सृष्टि स्थिति संहृतिभ्याम् नमो नमः शंकर पार्वतीभ्याम् नमः शिवाभ्याम् अतिसुंदराभ्याम् अत्यंतमासक्त हृदम्बुजाभ्याम् अशेषलोकैक हितंकराभ्याम् नमो नमः शंकर पार्वतीभ्याम् नमः शिवाभ्याम् कलिनाशनाभ्याम् कंकालकल्याण वपुरधराभ्याम् कैलासशैल स्थितदेवताभ्याम् नमो नमः शंकर पार्वतीभ्याम् नमः शिवाभ्याम्
अशुभापहाभ्याम् अशेषलोकैक विशेषिताभ्याम् अकुंठिताभ्याम् स्मृतिसंभृताभ्याम् नमो नमः शंकर पार्वतीभ्याम् नमः शिवाभ्याम् रथवाहनाभ्याम् रविन्दुवैश्वानर लोचनाभ्याम् राकाशशांकाभ मुखाम्बुजाभ्याम् नमो नमः शंकर पार्वतीभ्याम् नमः शिवाभ्याम् जटिलंधराभ्याम् जरामृतिभ्याञ्च विवर्जिताभ्याम् जनार्दनाब्जोद्भव पूजिताभ्याम् नमो शंकर पार्वतीभ्याम् नमः शिवाभ्याम् विषमेक्षणाभ्याम् बिल्वच्छदामल्लिकदामभृद्भ्याम् शोभावती शांतवतीश्वराभ्याम् नमो नमः शंकर पार्वतीभ्याम् नमः शिवाभ्याम् पशुपालकाभ्याम् जगत्रयी रक्षण बद्धहृद्भ्याम् समस्तदेवासुरपूजिताभ्याम् नमो नमः शंकर पार्वतीभ्याम् स्तोत्रं त्रिसंध्यं शिवपार्वतीयं भक्त्या पठे द्वादशकन्नरो यः स सर्वसौभाग्यफलानि भुङ्क्ते शतायुरन्ते शिवलोकमेति इति श्रीमच्छंकराचार्य विरचितं उमामहेश्वर स्तोत्रं संपूर्णम्।